नमो नमः। अद्य अहं प्रोफेसर डॉक्टर सुभाष चंद्र दास विलिखितस्य प्रणति पंचाशिकातः उनविंशति श्लोकं प्रस्तौमि। श्लोकः ईदृशः प्रतापविध्वस्त दशास्य वाद मुनि भ्रमच्चातकमोदनब्द प्रतापविध्वस्त दशास्य वाद मुनि भ्रमच्चातकमोदनब्द नवम्बुदश्यामलशोभनाङ्ग प्रपाहि राम त्वमुदारकाम प्रपाहि राम त्वमुदारकाम। अत्र रामावतारिणः श्रीविष्णोः वर्णनमस्ति। रामावतारे श्रीविष्णुना किम् अकृतं कृतं, किम् असाध्यं साधितं, किम् असाध्यं सिद्धं कृतवान्, तस्य विषये सामान्यतया कविना प्रोफेसर् दासमहोदयेन लिखितं। परन्तु सामान्योपि असामान्यः सूचयति महाशयं, द्योतयति पुराणाख्यं, रावणवधं सुनिश्चितं। सामान्यम् अस्ति वर्णनं, परन्तु असामान्यं भक्तकविना स्वकीयविचारधारया रामावतारस्य वर्णनं सुन्दरशब्दमाध्यमेन, अनुप्रासप्राचुर्यपदावलिभिः स्वकीयस्य भावः व्यञ्जितः, सत्यमेव अतीव हृदयग्राही अस्ति। प्रताप विध्वस्त दशास्य वाद, दशास्य वाद दश अस्य, अस्य नाम मुखं, वादः दश मुखे विचारं कुर्वाणः यः रावणः आसीत्, यः स्वकीयेन प्रतापेण सर्वं ध्वस्तं करोति स्म। मुनिभ्रमत् चातकमोदनाब्दः, अयं तु भिन्नः, परन्तु रावणस्य विषये कथितमस्ति। प्रतापविध्वस्तदशास्य वादः स्वकीयस्य प्रतापेन यः एकस्मिन् समये दशानां पण्डितानां मुखे यद् वाक्यं विभासति तद् वाक्यं स कथयितुं चिन्तयितुं समर्थः आसीत्। दशास्य वादः दशपण्डितानां बुद्धिः तस्य मस्तके एव आसीत्, यस्य प्रतापेन सर्वे प्रकम्पितः भवन्ति स्म। एतादृशः रावणः आसीत् यस्य संहारः श्रीरामेण कृतं। मुनिभ्रमच्चातकमोदनाब्दः, मुनयः चातकरूपेण यस्य रामस्य कृपां प्राप्तुम् अपेक्षमाणः भवन्ति, यथा चातकः अपेक्षमाणः भवति नववर्षाजलस्य बिन्दुं पातुं, तथैव श्रीरामचन्द्रस्य नयनमोहनस्य नवजलदश्यामलकान्तियुक्तस्य रामस्य दर्शनं कर्तुं यत्र सिद्धाः मुनयः कृततत्पराः कृतयत्नाः भवन्ति, कृतप्रयत्नशीलाः भवन्ति, एषः श्रीरामचन्द्रः अस्ति।
एषः अनेन श्रीरामचन्द्रेण रावणः हतः। एतादृशः श्रीरामचन्द्रः अस्माकं रक्षं विदधातु इति कवीना सुन्दरकान्तपदावलिभिः कृतं सुन्दरम् अस्तु, बहु सुन्दरतया वर्णितं प्रतापविध्वस्तदशास्यवाद मुनिभ्रमच्चातकमोदनाब्ध नवाम्बुदश्यामलशोभनाङ्ग प्रपाहि राम त्वमुदारकामः। उदारकामः रामचन्द्रः अस्माकं कल्याणं विदधाति इति सुन्दरतया वर्णनम् अत्र विद्यते। श्रीराम राम कीदृशः सर्वैः पूज्यते, सर्वेषां कृते प्रातस्मरः वर्तते, नित्यस्मरन्ति योगिनः श्रीरामचन्द्रं, तस्य वर्णनं सुन्दरतया श्रीजयदेवेन अपि कृतमस्ति। यथा वितरसि दीक्षुरणे दिक्पतिकामनीयं वितरसि दीक्षुरणे दिक्पतिकामनीयं दशमुखमूलिबलिं रमणीयं दशमुखमूलिबलिं रमणीयं केशवधृत रघुपतिवेश केशवधृत रघुपतिवेश जय जगदीश हरे जय जगदीश हरे जय जगदीश हरे जय जगदीश हरे नमो नमः।